याज्ञवल्क्य उवाच, शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् देदीप्यमानमकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यग्योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्रीमद्याज्ञवल्क्यमुनिविरचितं श्रीसूर्यकवचस्तोत्रं सम्पूर्णम्।